స్త్రీల మనోవాంఛా సిద్ధికి సిరి సిరిసంపదలకు శ్రీ గోమాత అష్టోత్తర శతనామావళి శ్రీమద్గోమాతీ కల్పవృక్ష సమానత సంపూజ్య గోమాత ప్రణమామ్యహం ఓం గుడదైనవే నమ ఘతదైనవే నమ ॐ तिलदेन वे नमः ॐ शर्करदेन वे नमः ॐ दधिदेन वे नमः ॐ रसदेन वे नमः ॐ सस्यरूपदेन वे नमः ॐ यज्ञप्रतिष्ठितायै नमः ॐ वेदप्रतिष्ठितायै नमः ॐ वेदषडङ्गरूपायै नमः ॐ क्षीरधारायै नमः ॐ अमृतवर्षिण्यै नमः ॐ अमृतरूपायै नमः ॐ अम्बारवायै नमः ॐ अगमरूपिण्यै नमः ॐ सर्वशास्त्रस्वरूपिण्यै नमः ॐ नन्दायै नमः ॐ सुभद्रायै नमः ॐ सुरभ्यै नमः ॐ सुशीलाय नमः ॐ बहुलाय नमः ॐ सम्पदाय नमः ॐ जमदग्निप्रियायै नमः ॐ भरद्वाजसेविन्यै नमः ॐ मधुदेनवे नमः ॐ जलदेनवे नमः ॐ क्षीरसम्भावायै नमः ॐ वसिष्ठाराज्यदेवतायै नमः ॐ आश्रितप्रमोदिन्यै नमः ॐ गौतमाचिष्टते नमः ॐ हरिप्रियायै नमः ॐ लक्ष्म्यै नमः ॐ ॐय नमः ॐ सम्पदे नमः ॐ पद्मायै नमः ॐ विभूच्यै नमः ॐ पार्वत्यै नमः ॐ ललितायै नमः ॐ गौर्यै नमः ॐ वुमायै नमः ओं शङ्करप्रियायै नमः ॐ गायत्र्यै नमः ॐ सात्र्यै नमः ॐ सरस्वत्यै नमः वं वेदसे नमः भानुमत्यै नमः ॐ भास्करप्रियायै नमः ं विष्णुप्रियायै नमः ॐ कृष्णप्रियायै नमः ॐ गवामादिष्ठात्रिदेव्यै नमः ॐ गवां पृध्वै नमः ॐ धनदाय नमः ॐ वसुधाय नमः ॐ बुद्धिदाय नमः ॐ रुद्धिदाय नमः ॐ मुक्तिदाय नमः ॐ सर्वकामदायै नमः ॐ रमायै नमः ॐ गवामाध्याय नमः ॐ गवामधिष्ठातिदेवतायै नमः ॐ पवित्ररूपायै नमः ॐ पूज्यायै नमः ॐ सर्वकामदायै नमः ॐ गवाम्बीजस्वरूपाय नमः ॐ राधाप्रियायै नमः ॐ कामदुगायै नमः ॐ कृष्णप्रियायै नमः ॐ कल्पवृक्षस्वरूपिण्यै नमः ॐ क्षीरोदार्णवसम्भवायै नमः ॐ क्षीरदायै नमः ॐ धनदायै नमः ॐ सुभद्रायै नमः ॐ ज्ञानबुद्धिदायै नमः ॐ सुभद्राय नमः ॐ गोत्रदायै नमः ॐ पुत्रादायै नमः ॐ पौत्रदायै नमः ॐ यशोदायै नमः ॐ रदायै नमः ॐ जयदात्र्यै नमः ॐ विष्णवांसम्भूतायै नमः ॐ जन्म मृत्युजरारोगहरायै नमः ॐ सम्पदार्नवतारकायै नमः ॐ कलिकलुषज्ञै नमः ॐ वेदशास्त्रविशारदायै नमः ॐ कल्मष नमः ॐ कामचारिणै नमः ॐ योगतत्परायै नमः ॐ काङ्क्षितप्रदायै नमः ॐ विष्णुब्रह्मादिसेवितायै नमः ॐ शङ्करवन्दितायै नमः ॐ शचीपूजितायै नमः ॐ मुरलीगानलोलायै नमः ॐ मुकुन्दप्रियायै नमः ॐ मुक्तामनिविभूषितायै नमः ॐ मुनिमानसचोरायै नमः ॐ मुरारिप्रमुखार्चितायै नमः ॐ सुन्दरगमनायै नमः ॐ बीजपूजितायै नमः ॐ सत्सम्प्रदायिन्यै नमः ॐ ऋग्वेदरूपिण्यै नमः ॐ सामवेदस्वरूपिण्यै नमः ॐ यजुर्वेदरूपिण्यै नमः ॐ अधर्वनवेदस्वरूपिन्यै नमः ॐ वेदशास्त्रस्वरूपिण्यै नमः ॐ विश्वरूपिण्यै नमः ॐ विमलात्मने नमः ॐ वीतदोषाय नमः ॐ रघुवंशप्रवर्धकायै नमः